श्रीभगवानुवाच। लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ। ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम्। श्री भगवान् उवाच। लोके अस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया अनघा। ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम्। श्रीभगवानुवाच। श्रीभगवानुवाच। लोकेऽस्मिन् द्विविधा निष्ठा। लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ। पुरा प्रोक्ता मया नघ। ज्ञानयोगेन साङ्ख्यानां। ज्ञानयोगेन साङ्ख्यानां। कर्मयोगेन योगिनाम्। कर्मयोगेन योगिनाम्। लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ। लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ। ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम्। ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम्। लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ। ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम्। लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ। ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम्।